श्री हनुमत सहस्त्र नाम स्तोत्रम्। ओम हनुमते नमः। ध्यानम्। प्रतप्त स्वर्ण वर्णाभम् संरक्तारुण लोचनम् सुग्रीवादियुतम् ध्यायेत् पीतांबर समावृतम् गोस्पदीकृत वारीशम् पुच्छमस्तकमीश्वरम् ज्ञानमुद्रांच विभ्राणम् सर्वालंकार भूषितम्। श्री रामचंद्र उवाच। हनुमान श्रीप्रदो वायुपुत्रो रुद्रो न गोजरः अमृत्युर्वीर वीरश्च ग्रामवासो जनाश्रयः। धनदो निर्गुणो कायो वीरो निधिपतिर्मुनिः पिंगाक्षो वरदो वाग्मी सीताशोक विनाशनः। शिवः सर्वपरो व्यक्तो व्यक्ताव्यक्तो रसाधरः पिंगकेशः पिंगरोमा श्रुतिगम्यः सनातनः। अनादिर्भगवान् देवो विश्वहेतुर्निरामयः आरोग्यकर्ता विश्वेशो विश्वनाथो हरीश्वरः। भर्गो रामो रामभक्तः कल्याणप्रकृतिः स्थिरः विश्वंभरो विश्वमूर्तिर्विश्वाकारोऽथ विश्वपः। विश्वात्मा विश्वसेव्योऽथ विश्व विश्वहरो रविः विश्वचेष्टो विश्वगम्यो विश्वधेयः कलाधरः। प्लवङ्गमः कपिश्रेष्ठो ज्येष्ठो वैद्यो वनेचरः। बालो वृद्धो युवा तत्त्वं तत्त्वगम्यः सखायजः। अञ्जनासूनुरभ्यग्रो ग्रामख्यातो धराधरः। भूर्भुवः स्वर्महर्लोको जनलोकस्तपोव्ययः। सत्यमोङ्कारगम्यश्च प्रणवो व्यापकोमलः। विश्वधर्मप्रतिष्ठाता रामेष्ठा फाल्गुनप्रियः। गोस्पदीकृतवारीसः पूर्णकामो धरापतिः। रक्षोघ्नः पुण्डरीकाक्ष शरणागतवत्सलः। जानकी प्राणदाता च रक्षा प्राणापहारकः। पूर्णः सत्यः पीतवासा दिवाकरसमप्रभः। देव्योद्यानविहारी च देवताभयभञ्जनः। भक्तोदयो भक्तलब्धो भक्तपालनतत्परः। द्रोणहर्ता शक्तिनेता शक्तिराक्षसमारकः। रक्षघ्नो रामदूतश्च शाकिनी जीवहारकः। बबुकारहतारार्तिर्गर्वपर्वतमर्दनः। हेतुस्त्वहेतुः प्रांशुश्च विश्वभर्ता जगद्गुरुः। जगन्नेता जगन्नाथो जगदीशो जनेश्वरः। जगद्धितो हरिः श्रीशो गरुणस्मयभञ्जनः। पार्थध्वजो वायुपुत्रोमितपुच्छोमितविक्रमः। ब्रह्मपुच्छः परब्रह्मपुच्छो रामेष्टकारकः। सुग्रीवादियुतो ज्ञानी वानरो वानरेश्वरः। कल्पस्थायी चिरञ्जीवी तपनश्च सदाशिवः। सन्नतः सद्गतिर्भुक्तिमुक्तिदः कीर्तिदायकः। कीर्तिः कीर्तिप्रदश्चैव समुद्रः श्रीपदः शिवः। भक्तोदयो भक्तगम्यो भक्तभाग्यप्रदायकः। उदधिक्रमणो देवः संसारभयनाशनः। वार्धिबन्धनकृद्विश्वजेता विश्वप्रतिष्ठितः। लङ्कारिः कालपुरुषो लङ्केशगृहभञ्जनः। भूतावासो वासुदेवो वसुस्त्रिभुवनेश्वरः। श्रीरामरूपः कृष्णस्तु लङ्काप्रसादभञ्जकः। कृष्णः कृष्णस्तुतः शान्तः शान्तिदो विश्वपावनः। विश्वभोक्तार्थमारघ्नो ब्रह्मचारी जितेन्द्रियः। ऊर्ध्वगोलाङ्गुलीमालीलाङ्गूलाहतराक्षसः। समीरतनुजो वीरो वीरता गोजयप्रदः। जगन्मङ्गलदः पुण्यः पुण्यश्रवणकीर्तनः। पुण्यकीर्तिः पुण्यगतिर्जगत्पावनपावनः। देवेशोजितमारोथ रामभक्तिविदायकः। ध्याता ध्येयोलयः साक्षी चेता चैतन्यविग्रहः। ज्ञानदः प्राणदः प्राणो जगत्प्राणः समीरणः। विभीषणप्रियः शूरः पिप्पलाश्रयसिद्धिदः। सिद्धः सिद्धाश्रयः कालो महोक्षः कालजान्तकः। लङ्केशनिधस्थायी लङ्कादाहक ईश्वरः। चन्द्रसूर्याग्निनेत्रश्च कालाग्निः प्रलयान्तकः। कपिलः कपिशः पुण्यराशिर्द्वादशराशिगः। सर्वाश्रयो प्रमेयात्मा रेवत्यादिनिवारकः। लक्ष्मणप्राणदाता च सीताजीवनहेतुकः। रामधेयो हृषीकेशो विष्णुभक्तो जटीबली। देवारिदर्पः होता धाता कर्ता जगत्प्रभुः। नगरग्रामपालश्च शुद्धो बुद्धो निरत्रपः। निरञ्जनो निर्विकल्पो गुणातीतो भयङ्करः। हनुमांश्च दुराराध्यस्तपः साध्यो महेश्वरः। जानकी धनशोकोत्थ तापहर्ता परात्परः। वाङ्मयः सदसद्रूपः कारणं प्रकृतेः परः।
भाग्यदो निर्मलो नेता पुच्छलंका विदाहकः पुच्छबद्ध यातु धानो यातु धानरिपुप्रियः छायापहारी भूतेशो लोकेश सद्गतिप्रदः प्लवंगमेश्वरः क्रोध क्रोधसंरक्तलोचनः सौम्यो गुरुः काव्यकर्ता भक्तानां च वरप्रदः भक्तानुकंपी विश्वेशः पुरुहूतः पुरंदरः क्रोधहर्ता तमोहर्ता भक्ता भयवरप्रदः अग्निर्विभावसुर्भास्वान् यमो निररितिरेव च वरुणो वायुगतिमान् वायुः कौबेर ईश्वरः रविश्चन्द्रः कुजः सौम्यो गुरुः काव्यः शनैश्चरः राहुर्केतुर्मरुद्धोता दाता हर्ता समीरजः मस्कीकृतदेवारिर्दैत्यारिर्मधुसूदनः कामः कपिः कामपालः कपिलो विश्वजीवनः भागीरथी पदाम्भोजः सेतुबन्धविशारदः स्वाहा स्वधाहभि कव्यं हव्यवाह प्रकाशकः स्वप्रकाशो महावीरो लघुरूर्जितविक्रमः उड्डीनोड्डीन गतिमान् सद्गतिः पुरुषोत्तमः जगदात्मा जगद्यो निर्जगदन्तो ह्यनन्तकः विपापमा निष्कलंकोऽथ महान् महदहंकृतिः खं वायु पृथ्वी चापो वह्निर्दिग्पाल एव च क्षेत्रज्ञः क्षेत्रहर्ता च पल्लवी कृतसागरः हिरण्मयः पुराणश्च खेचरो भूचरोमरः हिरण्यगर्भसूत्रात्मा राजराजो विशाम्पतिः वेदान्तवेद्य उद्गीतो वेदवेदाङ्गपारगः प्रतिग्रामस्थितः सद्यः स्फूर्तिदाता गुणाकरः नक्षत्रमाली भूतात्मा सुरभिः कल्पपादपः चिन्तामणिर्गुणनिधिः प्रजाधारो ह्यनुत्तमः पुण्यश्लोकः पुरारातिर्ज्योतिष्मान् सर्वरीपतिः किल्किलारावसन्त्रस्तभूतप्रेतपिशाचकः ऋणत्रयहरः सूक्ष्मः स्थूलः सर्वगतिः पुमान् अपस्मारहरः स्मर्ता श्रुतिर्गाथा स्मृतिर्मनुः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं यतीश्वरः नादरूपः परं ब्रह्म ब्रह्म पुरातनः एकोनेको जनः शुक्लः स्वयं ज्योतिरनाकुलः ज्योतिर्ज्योतिरनादिश्च सात्विको राजसस्तमः तमोहर्ता निरालम्बो निराकारो गुणाकरः गुणाश्रयो गुणमयो बृहत्कर्मा बृहद्यशाः बृहद्धनुर्बृहत्पादो बृहन्मूर्धा बृहत्स्वनः बृहत्कर्णो बृहन्नासो बृहद्बाहुर्बृहत्तनुः बृहज्जानुर्बृहत्कारो बृहत्पुच्छो बृहत्करः बृहद्गतिर्बृहत्सेव्यो बृहद्लोकफलप्रदः बृहच्छक्तिर्बृहद्वाञ्छाफलदो बृहदीश्वरः बृहल्लोकान्नुतो द्रष्टा विद्यादाता जगद्गुरुः देवाचार्यः सत्यवादी ब्रह्मवादी कलाधरः सप्तपातालगामी चामलयाचलसंश्रयः उत्तराशा स्थितः श्रीदो दिव्यौषधिवसः खगः शाखा मृगः कपीन्द्रोऽथ पुराणश्रुतिचञ्चुरः चतुर्ब्राह्मणो योगी योगगम्यः परावरः अनादिनिधनो व्यासो वैकुण्ठः पृथिवीपतिः अपराजितो जितारातिः सदानन्दोदयायुतः गोपालो गोपतिर्गोप्ता कालिकालपराशरः मनोवेगी सदा योगी संसारभयनाशनः तत्त्वदाताथ तत्त्वज्ञस्तत्त्वं तत्त्वप्रकाशकः शुद्धो बुद्धो नित्यमुक्तो भक्तराजो जयद्रथः प्रलयोमितमायश्च मायातीतो विमत्सरः मायाभर्जितरक्षाश्च मायानिर्मितविष्टपः मायाश्रयश्च निर्लेपो मायानिर्वर्तकः सुखं सुखी सुखप्रदो नागो महेशकृतसंस्तवः महेश्वरः सत्यसन्धः सर्वः कलिपावनः सहस्रकन्धरबलविध्वंसन विचक्षणः सहस्रबाहु सहजो द्विबाहुर्द्विभुजोमरः चतुर्भुजो दशभुजो हयग्रीवः खगाननः कपिवक्त्रः कपिपतिर्नरसिंहो महाद्युतिः भीषणो भावगो वन्द्यो वराहो वायुरूपधृक् लक्ष्मणप्राणदाता च पराजितदशाननः पारिजातनिवासी च वटुर्वचनकोविदः सुरसास्य विनिर्मुक्तः सिंहिका प्राणहारकः लङ्कालङ्कारविध्वंसी वृषदंशकरूपधृक् रात्रिसञ्चारकुशलो रात्रिञ्चरगृहाग्निदः किङ्करान्तकरो जम्बूमालिहन्तोग्ररूपधृक् आकाशचारी हरिगो मेघनादरणोत्सुकः मेघगम्भीरनिनदो महारावणकुलान्तकः कालनेमिप्राणहारी मकरीशापमोक्षदः
रसो रसज्ञः सम्मानो रूपं चक्षुः श्रुतिर्वचः घ्राणो गन्धस्पर्शनञ्च स्पर्शोऽहङ्कारमानगः नेति नेतीति गम्यश्च वैकुण्ठ भजनप्रियः गिरीशो गिरिजाकान्तो दुर्वासा कविरङ्गिराः भृगुर्वसिष्ठ च्यवनो नारदस्तुम्बरो मलः विश्वक्षेत्रो विश्वबीजो विश्वनेत्रश्च विश्वपः याजको यजमानश्च पावकः पितरस्तथा श्रद्धा बुद्धि क्षमा तन्द्रा मन्त्रो मन्त्रयिता स्वरः राजेन्द्रो भूपतिरुण्डमाली संसारसारथिः नित्यसम्पूर्णकामश्च भक्तकामधुगुत्तमः गणपः केशवो भ्राता पिता माता च मारुतिः सहस्रमूर्धानेकास्यः सहस्राक्षः सहस्रपात् कामजित् कामदहनः कामः कामफलप्रदः मुद्रापहारी रक्षोग्नाच्छितिभारहरो बलः नगदश्रायुधो विष्णुर्भक्ता भयवरप्रदः दर्पः दर्पदो दंष्ट्रा शतमूर्तिर्मूर्तिमान् महानिधिर्महाभागो महाभर्गो महर्धिदः महाकारो महायोगी महातेजा महाद्युतिः महासनो महानादो महामन्त्रो महामतिः महागमो महोदारो महादेवात्मको विभुः रौद्रकर्मा क्रूरकर्मा रत्ननाभः कृतागमः अम्बोधिलङ्घनः सिंहः सत्यधर्मप्रमोदनः जितामित्रो जयः सोमो विजयो वायुनन्दनः जीवदाता सहस्रांशुर्मुकुन्दो भूरि दक्षिणः सिद्धार्थः सिद्धिदः सिद्धसङ्कल्पः सिद्धिहेतुकः सप्तपातालचरणः सप्तर्षिगणवन्दितः सप्ताभिलङ्घनो वीरः सप्तदीपोरुमण्डलः सप्ताङ्गराज्यसुगदः सप्तमातृनिसेवितः सप्तस्वरलोकमुकुटः सप्तहोतासुराश्रयः सप्तछन्दोनिधि सप्तछन्दः सप्तजनाश्रयः सप्तसामोपगीतश्च सप्तपातालसंश्रयः मेधादः कीर्तिदः शोकाहारी दौर्भाग्यनाशनः सर्वरक्षाकरो गर्भदोषः पुत्रपौत्रदः प्रतिवादी मुखस्तम्भो रुष्टचित्तप्रसादनः पराविचारशमनो दुःखः बन्धमोक्षदः नवद्वारपुराधारो नवद्वारनिकेतनः नरनारायणस्तुत्यो नवनाथमहेश्वरः मेखली कवची खड्गीभ्राजिष्णुर्जिष्णुसारथिः बाहुयोजनविस्तीर्णा पुच्छः पुच्छः तासुरः दुष्टग्रहनिहन्ता चापि सा च ग्रहघातकः बालग्रहविनाशी च धर्मनेता कृपाकरः उग्रकृत्यश्चोग्रवेग उग्रनेतः शतक्रतुः शतमन्यूनुतः स्तुत्यः स्तुतिः स्तोता महाबलः समग्रगुणशाली च व्यग्रो रक्षो विनाशकः रक्षोऽग्निदाहो ब्रह्मेशः श्रीधरो भक्तवत्सलः मेघनादो मेघरूपो मेघवृष्टिनिवारकः मेघजीवनहेतुश्च मेघश्यामः परात्मकः समीरतनयो योद्धा नृत्यविद्याविशारदः अमोघो मोघदृष्टिश्च इष्टदोरिष्टनाशनः अर्थोऽनर्थापहारी च समर्थो रामसेवकः अर्थिवन्द्यो सुरारातिः पुण्डरीकाक्षः आत्मभूः सङ्कर्षणो विशुद्धात्मा विद्याराशिः सुरेश्वरः अचलोद्धारको नित्यः सेतुकृद्रामसारथिः आनन्दः परमानन्दो मत्स्यः कूर्मो निराश्रयः वाराहो नारसिंहश्च वामनोजमदग्निजः रामः कृष्णः शिवो बुद्धः कल्की रामाश्रयो हरिः नन्दीभृङ्गी च चण्डी च गणेशो गणसेवितः कर्माध्यक्षः सुराध्यक्षो विश्रामो जगतीपतिः जगन्नाथः कपीशश्च सर्वावासः सदाश्रयः सुग्रीवादिस्तुतो दान्तः सर्वकर्माप्लवङ्गमः नखदारितरक्षश्च नखयुद्धविशारदः कुशलः सुदनः शेषो वासिकस्तक्षकस्तथा स्वर्णवर्णो बलाढ्यश्च पुरुजेता घनासनः कैवल्यरूपः कैवल्यो गरुडः पन्नगोरगः किल्किलारावः तारातिर्गर्वपर्वतभेदनः वज्राङ्गो वज्रदष्ट्रश्च भक्तवज्रनिवारकः नखायुधो मणिग्रीवो ज्वालामाली च भास्करः प्रौढप्रतापस्तपनो भक्ततापनिवारकः शरणं जीवनं भोक्ता नानाचेष्टो ह्यचञ्चलः स्वस्तिमान् स्वस्तिदो दुःख सातनः पवनात्मजः पावनः पवनः कान्तो भक्तागः सह नो बली मेघनाधरिपुर्मेघनादसङ्घतराक्षसः क्षरोच्छरो विनीतात्मा वानरेशः सताङ्गतिः श्रीकण्ठः श्रीकण्ठश्च सहायः सह नायकः अस्थूलस्त्वनडुर्भर्गो दिव्यः संसृतिनाशनः
अध्यात्म विद्यासारश्च हृदयात्मकुशलः सुधी अकल्मषः सत्यहेतुः सत्यदः सत्यगोचरः सत्यगर्भः सत्यरूपः सत्यः सत्यपराक्रमः अञ्जना प्राणलिङ्गस्य वायुवंशोद्भवः शुभः भद्ररूपो रुद्ररूपः स्वरूपश्चित्ररूपदृक् मैनाकबन्दितः सूक्ष्मदर्शनो विजयो जयः क्रान्तदिङ्मण्डलो रुद्रः प्रकटीकृतविक्रमः कम्बुकण्ठः प्रसन्नात्मा ह्रस्वनासो वृकोदरः लम्बौष्ठः कुण्डली चित्रामाली योगविदाम्बरः विपश्चित्कविरानन्द विग्रहो नल्पशासनः फाल्गुनी सूनुरव्यग्रो योगात्मा योगतत्परः योगविद्योगकर्ता च योगयो निर्दिगम्बरः आकारादिहकारान्ता वर्णनिर्मितविग्रहः उलूखलमुख सिद्ध संस्तुतः प्रथमेश्वरः श्लिष्टजङ्घः श्लिष्टजानुः श्लिष्टपाणिः शिखाधरः सुशर्मामित शर्मा च नारायणपरायणः जिष्णुर्भविष्णुरोचिष्णुर्ग्रसिष्णुः स्थाणुरेव च हरिरुद्रानुसेकोऽथ कम्पनो भूमिकम्पनः गुणप्रवाहः सूत्रात्मा वीतरागस्तुतिप्रियः नागकन्या भयध्वंसी रुक्मवर्णः कपालभृत् अनाकुलो भवोपायो नपायो वेदपारगः अक्षरः पुरुषो लोकानाथऋक्षप्रभुर्दृढः अष्टाङ्गयोगफलभुक् सत्यसन्धः पुरुष्टुतः अश्मशानस्थाननिलयः प्रेतविद्रावणक्षमः पञ्चाक्षरपरः पञ्चामात्रिको रञ्जनध्वजः योगिनीवृन्दवन्द्यश्रीः शत्रुघ्नोऽनन्तविक्रमः ब्रह्मचारीरिन्द्रियरिपुर्धृतदण्डोदशात्मकः अप्रपञ्चः सदाचारः शूरसेनाविदारकः वृद्धः प्रमोदः आनन्दः सप्तदीपपतिन्धरः नवद्वारपुराधारः प्रत्यग्रहसामगायकः षट्चक्रधामस्वर्लोकाभयकृन्मानदोमदः सर्ववश्यकरः शक्तिरनन्तोऽनन्तमङ्गलः अष्टमूर्तिनयोपेतो विरूपः सुरसुन्दरः धूमकेतुर्महाकेतुः सत्यकेतुर्महारथः नन्दिप्रियः स्वतन्त्रश्च मेखिलीडमुरुप्रियः लौहाङ्गः सर्वविद्धन्वीखण्डलः सर्व ईश्वरः फलभुक्फलहस्तश्च सर्वकर्मफलप्रदः धर्माध्यक्षो धर्मपालो धर्मो धर्मप्रदोऽर्थदः पञ्चविंशतितत्त्वज्ञस्तारको ब्रह्मतत्परः त्रिमार्गवसतिर्भीमः सर्वदुःखनिबर्हणः ऊर्जस्वान्निष्कलः सूलिमौलिर्गर्जनिसाचरः रक्ताम्बरधरो रक्तो रक्तमाल्यो विभूषणः वनमाली शुभाङ्गश्च श्वेतः श्वेताम्बरो युवा जयो जय परिवारः सहस्रवदनः कपिः शाकिनी डाकिनी यक्ष रक्षोभूतप्रभञ्जकः सद्यो जातः कामगतिर्ज्ञानमूर्तिर्यशस्करः शम्भुतेजाः सार्वभौमो विष्णुभक्तः प्लवङ्गमः चतुर्नवतिमन्त्रज्ञः पौलस्त्यबलदर्पः सर्वलक्ष्मीप्रदः श्रीमान् अङ्गदप्रिय ईडितः स्मृतिबीजं सुरेशानः संसारभयनाशनः उत्तमः श्रीपरिवारः श्रितो रुद्रश्च कामधुक् उत्तमः श्रीपरिवारः श्रितो रुद्रश्च कामधुक् ॐ हनुमते नमः ध्यानम् प्रतप्तस्वर्णवर्णाभं संरक्तारुणलोचनं सुग्रीवादियुतं ध्यायेत् पीताम्बरसमावृतं गोस्पदीकृतवारीशं पुच्छमस्तकमीश्वरं ज्ञानमुद्राञ्च बिभ्राणं सर्वालङ्कारभूषितं श्रीरामचन्द्र उवाच हनूमान् श्रीप्रदो वायुपुत्रो रुद्रो नघोजरः अमृत्युर्वीरवीरश्च ग्रामवासो जनाश्रयः धनदो निर्गुणो कायो वीरो निधिपतिर्मुनिः पिङ्गाक्षो वरदो वाग्मी सीताशोकविनाशनः शिवः सर्वपरो व्यक्तो व्यक्ताव्यक्तो रसाधरः पिङ्गकेशः पिङ्गरोमा श्रुतिगम्यः सनातनः अनादिर्भगवान् देवो विश्वहेतुर्निरामयः आरोग्यकर्ता विश्वेशो विश्वनाथो हरीश्वरः भर्गो रामो रामभक्तः कल्याणप्रकृतिः स्थिरः विश्वम्भरो विश्वमूर्तिर्विश्वाकारोऽथ विश्वपः विश्वात्मा विश्वसेव्योऽथ विश्वविश्वहरोरविः विश्वचेष्टो विश्वगम्यो विश्वधेयः कलाधरः प्लवङ्गमः कपिश्रेष्ठो ज्येष्ठो वैद्यो वनेचरः बालो वृद्धो युवा तत्त्वं तत्त्वगम्यः सखायजः अञ्जनासूनुरव्यग्रो ग्रामख्यातो धराधरः
भूर्भुवः स्वर्महर्लोको जनलोकस्तपोव्ययः सत्यमोंकार गम्यस्य प्रणवो व्यापको मलः विश्वधर्म प्रतिष्ठाता रामेष्टा फाल्गुन प्रियः गोस्वदी कृतवारीसः पूर्णकामो धरापतिः रक्षोघ्नः पुण्डरीकाक्ष शरणागत वत्सलः जानकी प्राणदाता च रक्षा प्राणापहारकः पूर्णः सत्यः पीतवासा दिवाकर समप्रभः देव्यो ध्यान विहारी च देवता भयभञ्जनः भक्तोदयो भक्तलब्धो भक्तपालन तत्परः द्रोणहर्ता शक्तिनेता शक्तिराक्षसमारकः रक्षघ्नो रामदूतश्च शाकिनी जीवहारकः बबुकार हतारार्तिर्गर्वपर्वतमर्दनः हेतुस्त्वहेतुः प्रांशुश्च विश्वभर्ता जगद्गुरुः जगन्नेता जगन्नाथो जगदीशो जनेश्वरः जगद्धितो हरिः श्रीशो गरुणस्मयभञ्जनः पार्थध्वजो वायुपुत्रोमितपुच्छोमितविक्रमः ब्रह्मपुच्छः परब्रह्मपुच्छो रामेष्टकारकः सुग्रीवादियुतो ज्ञानी वानरो वानरेश्वरः कल्पस्थायी चिरंजीवी तपनश्च सदाशिवः सन्नतः सद्गतिर्भुक्तिमुक्तिदः कीर्तिदायकः कीर्तिः कीर्तिप्रदश्चैव समुद्रः श्रीपदः शिवः भक्तोदयो भक्तगम्यो भक्तभाग्यप्रदायकः उदधिक्रमणो देवः संसारभयनाशनः वार्धिबन्धनकृद्विश्वजेता विश्वप्रतिष्ठितः लङ्कारिः कालपुरुषो लङ्केशगृहभञ्जनः भूतावासो वासुदेवो वसुस्त्रिभुवनेश्वरः श्रीरामरूपः कृष्णस्तु लङ्काप्रसादभञ्जकः कृष्णः कृष्णस्तुतः शान्तः शान्तिदो विश्वपावनः विश्वभोक्तार्थमारघ्नो ब्रह्मचारी जितेन्द्रियः ऊर्ध्वगोलाङ्गुलीमालीलाङ्गूलाहतराक्षसः समीरतनुजो वीरो वीरता गोजयप्रदः जगन्मङ्गलदः पुण्यः पुण्यश्रवणकीर्तनः पुण्यकीर्तिः पुण्यगतिर्जगत्पावनपावनः देवेशो जितमारोथ रामभक्तिविदायकः ध्याता ध्येयोलयः साक्षी चेता चैतन्यविग्रहः ज्ञानदः प्राणदः प्राणो जगत्प्राणः समीरणः विभीषणप्रियः शूरः पिप्पलाश्रयसिद्धिदः सिद्धः सिद्धाश्रयः कालो महोक्षः कालजान्तकः लङ्केशनिधस्थायी लङ्कादाहक ईश्वरः चन्द्रसूर्याग्निनेत्रश्च कालाग्निः प्रलयान्तकः कपिलः कपिशः पुण्यराशिर्द्वादश राशिगः सर्वाश्रयो प्रमेयात्मा रेवत्यादिनिवारकः लक्ष्मणप्राणदाता च सीताजीवनहेतुकः रामधेयो हृषीकेशो विष्णुभक्तो जटीबली देवारिदर्पः होता धाता कर्ता जगत्प्रभुः नगरग्रामपालश्च शुद्धो बुद्धो निरत्रपः निरञ्जनो निर्विकल्पो गुणातीतो भयङ्करः हनुमांश्च दुराराध्यस्तपः साध्यो महेश्वरः जानकी धनशोकोत्थतापहर्ता परात्परः वाङ्मयः सदसद्रूपः कारणं प्रकृतेः परः भाग्यदो निर्मलो नेता पुच्छलङ्काविदाहकः पुच्छबद्ध यातु धानो यातु धानरिपुप्रियः छायापहारी भूतेशो लोकेश सद्गतिप्रदः प्लवङ्गमेश्वरः क्रोधः क्रोधसंरक्तलोचनः सौम्यो गुरुः काव्यकर्ता भक्तानां च वरप्रदः भक्तानुकम्पी विश्वेशः पुरुहूतः पुरन्दरः क्रोधहर्ता तमोहर्ता भक्ता भयवरप्रदः अग्निर्विभावसुर्भास्वान् यमो निररितिरेव च वरुणो वायुगतिमान् वायुः कौबेर ईश्वरः रविश्चन्द्रः कुजः सौम्यो गुरुः काव्यः शनैश्चरः राहुर्केतुर्मरुद्धोता दाता हर्ता समीरजः मस्कीकृतदेवारिर्दैत्यारिर्मधुसूदनः कामः कपिः कामपालः कपिलो विश्वजीवनः भागीरथी पदाम्भोजः सेतुबन्धविशारदः स्वाहा स्वधाहभिः कव्यं हव्यवाह प्रकाशकः स्वप्रकाशो महावीरो लघुरूर्जितविक्रमः उड्डीनोड्डीनगतिमान् सद्गतिः पुरुषोत्तमः जगदात्मा जगद्योनिर्जगदन्तो ह्यनन्तकः विपापुमा निष्कलङ्कोऽथ महान् महदहङ्कृतिः खं वायुपृथिवी चापो वह्निर्दिग्पाल एव च क्षेत्रज्ञः क्षेत्रहर्ता च पल्लवीकृतसागरः हिरण्मयः पुराणश्च खेचरो भूचरोमरः हिरण्यगर्भः सूत्रात्मा राजराजो विशाम्पतिः
वेदांत वेद्य उद्गीतो वेद वेदांग पारगः प्रतिग्राम स्थितः सद्यः स्फूर्तिदाता गुणाकरः नक्षत्रमाली भूतात्मा सुरभि कल्पपादपः चिंतामणिर्गुणनिधि प्रजाधारो हनुत्तमः पुण्यश्लोकः पुरारातिर्ज्योतिष्मान् सर्वरीपतिः किल्किलाराव संत्रस्तभूत प्रेतपिशाचकः ऋणत्रयहरः सूक्ष्मः स्थूलः सर्वगतिः पुमान् अपस्मारहरः स्मर्ता श्रुतिर्गाथा स्मृतिर्मनुः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं यतीश्वरः नादरूपः परं ब्रह्म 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 पुरातनः एकोनेको जनः शुक्लः स्वयं ज्योतिरनाकुलः ज्योतिर्ज्योतिरनादिश्च सात्विको राजसस्तमः तमोहर्ता निरालम्बो निराकारो गुणाकरः गुणाश्रयो गुणमयो बृहत्कर्मा बृहद्यशाः बृहद्धनुर्बृहत्पादो बृहन्मूर्धा बृहत्स्वनः बृहत्कर्णो बृहन्नासो बृहद्बाहुर्बृहत्तनुः बृहज्जानुर्बृहत्कारो बृहत्पुच्छो बृहत्करः बृहद्गतिर्बृहत्सेव्यो बृहद्लोकफलप्रदः बृहच्छक्तिर्बृहद्वाञ्छाफलदो बृहदीश्वरः बृहल्लोकान्नुतो द्रष्टा विद्यादाता जगद्गुरुः देवाचार्यः सत्यवादी ब्रह्मवादी कलाधरः सप्तपातालगामी चामलयाचलसंश्रयः उत्तराशा स्थितः श्रीदो दिव्यौषधिवसः खगः शाखा मृगः कपीन्द्रोऽथ पुराणश्रुतिचञ्चुरः चतुर्ब्राह्मणो योगी योगगम्यः परावरः अनादिनिधनो व्यासो वैकुण्ठः पृथिवीपतिः अपराजितो जितारातिः सदानन्दो दयायुतः गोपालो गोपतिर्गोप्ता कालिकालपराशरः मनोवेगी सदा योगी संसारभयनाशनः तत्त्वदाताथ तत्त्वज्ञस्तत्त्वं तत्त्वप्रकाशकः शुद्धो बुद्धो नित्यमुक्तो भक्तराजो जयद्रथः प्रलयोमितमायश्च मायातीतो विमत्सरः मायाभर्जितरक्षाश्च मायानिर्मितविष्टपः मायाश्रयश्च निर्लेपो मायानिर्वर्तकः सुखं सुखी सुखप्रदो नागो महेशकृतसंस्तवः महेश्वरः सत्यसन्धः सर्वः कलिपावनः सहस्रकन्धरबलविध्वंसन विचक्षणः सहस्रबाहुः सहजो द्विबाहुर्द्विभुजोऽमरः चतुर्भुजो दशभुजो हयग्रीवः खगाननः कपिवक्त्रः कपिपतिर्नरसिंहो महाद्युतिः भीषणो भावगोवन्द्यो वराहो वायुरूपधृक् लक्ष्मणप्राणदाता च पराजितदशाननः पारिजातनिवासी च वटुर्वचनकोविदः सुरसास्य विनिर्मुक्तः सिंहिका प्राणहारकः लङ्कालङ्कारविध्वंसी वृषदंशकरूपधृक् रात्रिसञ्चारकुशलो रात्रिञ्चरगृहाग्निदः किङ्करान्तकरो जम्बूमालिहन्तोग्ररूपधृक् आकाशचारी हरिगो मेघनादरणोत्सुकः मेघगम्भीरनिनदो महारावणकुलान्तकः कालनेमि प्राणहारी मकरी सापमोक्षदः रसोरसज्ञः सम्मानो रूपं चक्षुः श्रुतिर्वचः घ्राणो गन्धस्पर्शनञ्च स्पर्शोऽहङ्कारमानगः नेति नेतीति गम्यश्च वैकुण्ठभजनप्रियः गिरीशो गिरिजाकान्तो दुर्वासा कविरङ्गिराः भृगुर्वसिष्ठच्यवनो नारदस्तुम्बरोमलः विश्वक्षेत्रो विश्वबीजो विश्वनेत्रश्च विश्वपः याजको यजमानश्च पावकः पितरस्तथा श्रद्धा बुद्धिक्षमा तन्द्रा मन्त्रो मन्त्रयिताश्वरः राजेन्द्रो भूपतिरुण्डमाली संसारसारथिः नित्यसम्पूर्णकामश्च भक्तकामधुगुत्तमः गणपः केशवो भ्राता पिता माता च मारुतिः सहस्रमूर्धानेकास्यः सहस्राक्षः सहस्रपात् कामजित् कामदहना कामः कामफलप्रदः मुद्रापहारी रक्षोग्नाच्छितिभारहरो बलः नगदश्रायुधो विष्णुर्भक्ता भयवरप्रदः दर्पः दर्पदो दंष्ट्रा शतमूर्तिर्मूर्तिमान् महानिधिर्महाभागो महाभर्गो महर्धिदः महाकारो महायोगी महातेजा महाद्युतिः महासनो महानादो महामन्त्रो महामतिः महागमो महोदारो महादेवात्मको विभुः रौद्रकर्मा क्रूरकर्मा रत्ननाभः कृतागमः अम्बोधिलङ्घनः सिंहः सत्यधर्मप्रमोदनः जितामित्रो जयः सोमो विजयो वायुनन्दनः जीवदाता सहस्रांशुर्मुकुन्दो भूरिदक्षिणः
सिद्धार्था सिद्धिदः सिद्धसंकल्पः सिद्धिहेतुकः सप्तपातालचरणः सप्तर्षिगणवन्दितः सप्ताब्धिलङ्घनो वीरः सप्तदीपोरुमण्डलः सप्ताङ्गराज्यसुगदः सप्तमातृनिसेवितः सप्तस्वरलोकमुकुटः सप्तहोताशुराश्रयः सप्तछन्दोनिधि सप्तछन्दः सप्तजनाश्रयः सप्तसामोपगीतश्च सप्तपातालसंश्रयः मेधादः कीर्तिदः शोकाहारी दौर्भाग्यनाशनः सर्वरक्षाकरो गर्भदोषः पुत्रपौत्रदः प्रतिवादी मुखस्तम्भोरुष्टचित्तप्रसादनः पराभिचारशमनो दुःखः बन्धमोक्षदः नवद्वारपुराधारो नवद्वारनिकेतनः नरनारायणस्तुत्यो नवनाथमहेश्वरः मेखलीकवची खड्गीभ्राजिष्णुर्जिष्णुसारथिः बाहुयोजनविस्तीर्णापुच्छः पुच्छहतासुरः दुष्टग्रहनिहन्ता चापि सा च ग्रहघातकः बालग्रहविनाशी च धर्मनेता कृपाकरः उग्रकृत्यश्चोग्रवेग उग्रनेतः शतक्रतुः शतमन्यूनुतः स्तुत्यः स्तुतिः स्तोता महाबलः समग्रगुणशाली च व्यग्रो रक्षो विनाशकः रक्षोऽग्निदाहो ब्रह्मेशः श्रीधरो भक्तवत्सलः मेघनादो मेघरूपो मेघवृष्टिनिवारकः मेघजीवनहेतुश्च मेघः श्यामः परात्मकः समीरतनयो योद्धा नृत्यविद्याविशारदः अमोघो मोघदृष्टिश्च इष्टदोरिष्टनाशनः अर्थोऽनर्थापहारी च समर्थो रामसेवकः अर्थिवन्द्योऽसुरारातिः पुण्डरीकाक्षः आत्मभूः सङ्कर्षणो विशुद्धात्मा विद्याराशिः सुरेश्वरः अचलोद्धारको नित्यः सेतुकृद्रामसारथिः आनन्दः परमानन्दो मत्स्यः कूर्मो निराश्रयः वाराहो नारसिंहश्च वामनोजमदग्निजः रामः कृष्णः शिवो बुद्धः कल्की रामाश्रयो हरिः नन्दीभृङ्गी च चण्डी च गणेशो गणसेवितः कर्माध्यक्षः सुराध्यक्षो विश्रामो जगतीपतिः जगन्नाथः कपीशश्च सर्वावासः सदाश्रयः सुग्रीवादिस्तुतोदान्तः सर्वकर्माप्लवङ्गमः नखदारितरक्षश्च नखयुद्धविशारदः कुशलः सुदनः शेषो वासिकस्तक्षकस्तथा स्वर्णवर्णो बलाढ्यश्च पुरुजेता घनाशनः कैवल्यरूपः कैवल्यो गरुडः पन्नगोरगः किल्किलारावः तारातिर्गर्वपर्वतभेदनः वज्राङ्गो वज्रदष्ट्रश्च भक्तवज्रनिवारकः नखायुधो मणिग्रीवो ज्वालामाली च भास्करः प्रौढप्रतापस्तपनो भक्ततापनिवारकः शरणं जीवनं भुक्ता नानाचेष्टो ह्य चञ्चलः स्वस्तिमान् स्वस्तिदो दुःख सातनः पवनात्मजः पावनः पवनः कान्तो भक्तागः सहनो बली मेघनाधरिपुर्मेघनादसङ्गतराक्षसः क्षरोच्छरो विनीतात्मा वानरेशः सताङ्गतिः श्रीकण्ठ श्रीकण्ठस्य सहायः सह नायकः अस्थूलस्त्वनडुर्भर्गो दिव्यः संसृतिनाशनः अध्यात्मविद्यासारश्च हृद्यात्मकुशलः सुधी अकल्मषः सत्यहेतुः सत्यदः सत्यगोचरः सत्यगर्भः सत्यरूपः सत्यः सत्यपराक्रमः अञ्जनाप्राणलिङ्गश्च वायुवंशोद्भवः शुभः भद्ररूपो रुद्ररूपः स्वरूपश्चित्ररूपधृक् मैनाकबन्दितः सूक्ष्मदर्शनो विजयो जयः क्रान्तदिङ्मण्डलो रुद्रः प्रकटीकृतविक्रमः कम्बुकण्ठः प्रसन्नात्मा ह्रस्वनाशो वृकोदरः लम्बौष्ठः कुण्डली चित्रमाली योगविदाम्बरः विपश्चित्कविरानन्द विग्रहो नल्पशासनः फाल्गुनी सूनुरव्यग्रो योगात्मा योगतत्परः योगविद्योगकर्ता च योगयो निर्दिगम्बरः आकारादिहकारान्ता वर्णनिर्मितविग्रहः उलूखलमुखः सिद्धः संस्तुतः प्रथमेश्वरः श्लिष्टजङ्घः श्लिष्टजानुः श्लिष्टपाणिः शिखाधरः सुशर्मामितशर्मा च नारायणपरायणः जिष्णुर्भविष्णुरोचिष्णुर्ग्रसिष्णुः स्थाणुरेव च हरिरुद्रानुशेकोऽथ कम्पनो भूमिकम्पनः गुणप्रवाहः सूत्रात्मा वीतरागस्तुतिप्रियः नागकन्याभयध्वंसी रुक्मवर्णः कपालभृत् अनाकुलो भवोपायो नपायो वेदपारगः अक्षरः पुरुषो लोकनाथऋक्षप्रभुर्दृढः अष्टाङ्गयोगफलभुक् सत्यसन्दः पुरुष्टुतः
अश्मशानस्थान निलयः प्रेत विद्रावणक्षमः पञ्चाक्षरपरः पञ्चामात्रिको रञ्जनध्वजः योगिनी वृन्दवन्द्यश्रीः शत्रुघ्नोऽनन्त विक्रमः ब्रह्मचारीरिन्द्रिय रिपुर्धृतदण्डोदसात्मकः अप्रपञ्चः सदाचारः शूरसेनाविदारकः वृद्धः प्रमोदः आनन्दः सप्तदीपपतिन्धरः नवद्वारपुराधारः प्रत्यग्रः सामगायकः षट्चक्रधाम स्वर्लोकाभयकृन्मानदोमदः सर्ववश्यकरः शक्तिरनन्तोऽनन्तमङ्गलः अष्टमूर्तिनयोपेतो विरूपः सुरसुन्दरः धूमकेतुर्महाकेतुः सत्यकेतुर्महारथः नन्दिप्रियः स्वतन्त्रश्च मेखिलीडमुरुप्रियः लौहाङ्गः सर्वविद्धन्वी खण्डलः सर्व ईश्वरः फलभुक्फलहस्तश्च सर्वकर्मफलप्रदः धर्माध्यक्षो धर्मपालो धर्मो धर्मप्रदोर्थदः पञ्चविंशतितत्त्वज्ञस्तारको ब्रह्मतत्परः त्रिमार्गवसतिर्भीमः सर्वदुःखनिबर्हणः ऊर्जस्वान्निष्कलः शूलिमौलिर्गर्जनिसाचरः रक्ताम्बरधरो रक्तो रक्तमाल्यो विभूषणः वनमाली शुभाङ्गश्च श्वेतः श्वेताम्बरो युवा जयो जय परिवारः सहस्रवदनः कपिः शाकिनी डाकिनी यक्ष रक्षोभूतप्रभञ्जकः सद्यो जातः कामगतिर्ज्ञानमूर्तिर्यशस्करः शम्भुतेजाः सार्वभौमो विष्णुभक्तः प्लवङ्गमः चतुर्नवतिमन्त्रज्ञः पौलस्त्यबलदर्पः सर्वलक्ष्मीप्रदः श्रीमान् अङ्गदप्रिय ईडितः स्मृतिबीजं सुरेशान संसारभयनाशनः उत्तमः श्रीपरिवारः श्रितो रुद्रश्च कामधुक् उत्तमः श्रीपरिवारः श्रितो रुद्रश्च कामधुक् ॐ हनुमते नमः। ध्यानम्। प्रतप्तस्वर्णवर्णाभं संरक्तारुणलोचनं सुग्रीवादियुतं ध्यायेत् पीताम्बरसमावृतं गोस्पदीकृतवारीशं पुच्छमस्तकमीश्वरं ज्ञानमुद्राञ्च बिभ्राणं सर्वालङ्कारभूषितं श्रीरामचन्द्र उवाच हनुमान् श्रीप्रदो वायुपुत्रो रुद्रो नघोजरः अमृत्युर्वीरवीरश्च ग्रामवासो जनाश्रयः धनदो निर्गुणो कायो वीरो निधिपतिर्मुनिः पिङ्गाक्षो वरदो वाग्मी सीताशोकविनाशनः शिवः सर्वपरो व्यक्तो व्यक्ताव्यक्तो रसाधरः पिङ्गकेशः पिङ्गरोमा श्रुतिगम्यः सनातनः अनादिर्भगवान् देवो विश्वहेतुर्निरामयः आरोग्यकर्ता विश्वेशो विश्वनाथो हरीश्वरः भर्गो रामो रामभक्तः कल्याणप्रकृतिः स्थिरः विश्वम्भरो विश्वमूर्तिर्विश्वाकारोऽथ विश्वपः विश्वात्मा विश्वसेव्योऽथ विश्व विश्वहरोरविः विश्वचेष्टो विश्वगम्यो विश्वधेयः कलाधरः प्लवङ्गमः कपिश्रेष्ठो ज्येष्ठो वैद्यो वनेचरः बालो वृद्धो युवा तत्त्वं तत्त्वगम्यः सखाह्यजः अञ्जनासूनुरव्यग्रो ग्रामख्यातो धराधरः भूर्भुवः स्वर्महर्लोको जनलोकस्तपोव्ययः सत्यमोङ्कारगम्यश्च प्रणवो व्यापकोमलः विश्वधर्मप्रतिष्ठाता रामेष्ठः फाल्गुनप्रियः गोस्पदीकृतवारीशः पूर्णकामो धरापतिः रक्षोघ्नः पुण्डरीकाक्षः शरणागतवत्सलः जानकी प्राणदाता च रक्षः प्राणापहारकः पूर्णः सत्यः पीतवासा दिवाकरसमप्रभः देव्योद्यानविहारी च देवताभयभञ्जनः भक्तोदयो भक्तलब्धो भक्तपालनतत्परः द्रोणहर्ता शक्तिनेता शक्तिराक्षसमारकः रक्षघ्नो रामदूतश्च शाकिनीजीवहारकः बबुकारहतारार्तिर्गर्वपर्वतमर्दनः हेतुस्त्वहेतुः प्रांशुश्च विश्वभर्ता जगद्गुरुः जगन्नेता जगन्नाथो जगदीशो जनेश्वरः जगद्धितो हरिः श्रीशो गरुणस्मयभञ्जनः पार्थध्वजो वायुपुत्रोमितपुच्छोमितविक्रमः ब्रह्मपुच्छः परब्रह्मपुच्छो रामेष्टकारकः सुग्रीवादियुतो ज्ञानी वानरो वानरेश्वरः कल्पस्थायी चिरञ्जीवी तपनश्च सदाशिवः सन्नतः सद्गतिर्भुक्तिमुक्तिदः कीर्तिदायकः कीर्तिः कीर्तिप्रदश्चैव समुद्रः श्रीपदः शिवः भक्तोदयो भक्तगम्यो भक्तभाग्यप्रदायकः उदधिक्रमणो देवः संसारभयनाशनः
वार्धिबंधन कृद्विश्वजेता विश्वप्रतिष्ठितः लंकारी कालपुरुषो लंकेशगृहभञ्जनः भूतावासो वासुदेवो वसुस्त्रिभुवनेश्वरः श्रीरामरूपः कृष्णस्तु लंकाप्रसादभञ्जकः कृष्णः कृष्णस्तुतः शान्तः शान्तिदो विश्वपावनः विश्वभोक्ताथ मारघ्नो ब्रह्मचारी जितेन्द्रियः ऊर्ध्वगोलाङ्गुलीमालीलाङ्गूलाहतराक्षसः समीरतनुजो वीरो वीरतागो जयप्रदः जगन्मङ्गलदः पुण्यः पुण्यश्रवणकीर्तनः पुण्यकीर्तिः पुण्यगतिर्जगत्पावनपावनः देवेशोजितमारोथ रामभक्तिविदायकः ध्याता ध्येयोलयः साक्षी चेता चैतन्यविग्रहः ज्ञानदः प्राणदः प्राणो जगत्प्राणः समीरणः विभीषणप्रियः शूरः पिप्पलाश्रयसिद्धितः सिद्धः सिद्धाश्रयः कालो महोक्षः कालजान्तकः लङ्केशनिधस्थायी लङ्कादाहक ईश्वरः चन्द्रसूर्याग्निनेत्रश्च कालाग्निः प्रलयान्तकः कपिलः कपिशः पुण्यराशिर्द्वादशराशिगः सर्वाश्रयो प्रमेयात्मा रेवत्यादिनिवारकः लक्ष्मणप्राणदाता च सीताजीवनहेतुकः रामधेयो हृषीकेशो विष्णुभक्तो जटीबली देवारिदर्पः होता धाता कर्ता जगत्प्रभुः नगरग्रामपालश्च शुद्धो बुद्धो निरत्रपः निरञ्जनो निर्विकल्पो गुणातीतो भयङ्करः हनुमांश्च दुराराध्यस्तपः साध्यो महेश्वरः जानकी धनशोकोत्थ तापहर्ता परात्परः वाङ्मयः सदसद्रूपः कारणं प्रकृतेः परः भाग्यदो निर्मलो नेता पुच्छलङ्काविदाहकः पुच्छबद्ध यातुधानो यातुधानरिपुप्रियः छायापहारी भूतेशो लोकेश सद्गतिप्रदः प्लवङ्गमेश्वरः क्रोधः क्रोधसंरक्तलोचनः सौम्यो गुरुः काव्यकर्ता भक्तानां च वरप्रदः भक्तानुकम्पी विश्वेशः पुरुहूतः पुरन्दरः क्रोधहर्ता तमोहर्ता भक्ता भयवरप्रदः अग्निर्विभावसुर्भास्वान् यमो निररितिरेव च वरुणो वायुगतिमान् वायुः कौबेर ईश्वरः रविश्चन्द्रः कुजः सौम्यो गुरुः काव्यः शनैश्चरः राहुर्केतुर्मरुद्धोता दाता हर्ता समीरजः मस्कीकृतदेवारिर्दैत्यारिर्मधुसूदनः कामः कपिः कामपालः कपिलो विश्वजीवनः भागीरथी पदाम्भोजः सेतुबन्धविशारदः स्वाहा स्वधाहभिः कव्यं हव्यवाह प्रकाशकः स्वप्रकाशो महावीरो लघुरूर्जितविक्रमः उड्डीनोड्डीनगतिमान् सद्गतिः पुरुषोत्तमः जगदात्मा जगद्योनिर्जगदन्तो ह्यनन्तकः विपापुमा निष्कलङ्कोऽथ महान् महदहङ्कृतिः खं वायु पृथिवी चापो वह्निर्दिग्पाल एव च क्षेत्रज्ञः क्षेत्रहर्ता च पल्लवीकृतसागरः हिरण्मयः पुराणश्च खेचरो भूचरोमरः हिरण्यगर्भः सूत्रात्मा राजराजो विशाम्पतिः वेदान्तवेद्य उद्गीतो वेदवेदाङ्गपारगः प्रतिग्रामस्थितः सद्यः स्फूर्तिदाता गुणाकरः नक्षत्रमालीभूतात्मा सुरभिकल्पपादपः चिन्तामणिर्गुणनिधिः प्रजाधारो ह्यनुत्तमः पुण्यश्लोकः पुरारातिर्ज्योतिष्मान् सर्वरीपतिः किल्किलारावसन्त्रस्तभूतप्रेतपिशाचकः ऋणत्रयहरः सूक्ष्मः स्थूलः सर्वगतिः पुमान् अपस्मारहरः स्मर्ता श्रुतिर्गाथा स्मृतिर्मनुः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं यतीश्वरः नादरूपः परं ब्रह्म ब्रह्म पुरातनः एकोनेको जनः शुक्लः स्वयं ज्योतिरनाकुलः ज्योतिर्ज्योतिरनादिश्च सात्विको राजसस्तमः तमोहर्ता निरालम्बो निराकारो गुणाकरः गुणाश्रयो गुणमयो बृहत्कर्मा बृहद्यशाः बृहद्धनुर्बृहत्पादो बृहन्मूर्धा बृहत्स्वनः बृहत्कर्णो बृहन्नासो बृहद्बाहुर्बृहत्तनुः बृहज्जानुर्बृहत्कारो बृहत्पुच्छो बृहत्करः बृहद्गतिर्बृहत्सेव्यो बृहद्लोकफलप्रदः बृहच्छक्तिर्बृहद्वाञ्छाफलदो बृहदीश्वरः बृहल्लोकान्नुतो द्रष्टा विद्यादाता जगद्गुरुः देवाचार्यः सत्यवादी ब्रह्मवादी कलाधरः सप्तपातालगामी च मलयाचलसंश्रयः उत्तराशास्थितः श्रीदो दिव्यौषधिवसः खगः
शाखा मृग कपींद्रोथ पुराण श्रुति चंचुर चतुर ब्राह्मणो योगी योग गम्य परावर अनादि निधनो व्यासो वैकुंठ पृथ्वीपति अपराजितो जिता राति सदानंदो दयायुतः गोपालो गोपतिर्गोप्ता कालिकाल पराशरः मनोवेगी सदा योगी संसार भयनाशनः तत्त्वदाताथ तत्त्वज्ञस्तत्त्वं तत्त्वप्रकाशकः शुद्धो बुद्धो नित्यमुक्तो भक्तराजो जयद्रथः प्रलयो मितमायश्च मायातीतो विमत्सरः मायाभर्जितरक्षाश्च मायानिर्मितविष्टपः मायाश्रयश्च निर्लेपो मायानिर्वर्तकः सुखं सुखी सुखप्रदो नागो महेशकृतसंस्तवः महेश्वरः सत्यसन्धः सर्वः कलिपावनः सहस्रकन्धरबलविध्वंसन विचक्षणः सहस्रबाहुः सहजो द्विबाहुर्द्विभुजो वरः चतुर्भुजो दशभुजो हयग्रीवः खगाननः कपिवक्त्रः कपिपतिर्नरसिंहो महाद्युतिः भीषणो भावगो वन्द्यो वराहो वायुरूपधृक् लक्ष्मणप्राणदाता च पराजितदशाननः पारिजातनिवासी च वटुर्वचनकोविदः सुरसास्य विनिर्मुक्तः सिंहिका प्राणहारकः लङ्कालङ्कारविध्वंसी वृषदंशकरूपधृक् रात्रिसञ्चारकुशलो रात्रिञ्चरगृहाग्निदः किङ्करान्तकरो जम्बूमालिहन्तोग्ररूपधृक् आकाशचारी हरिगो मेघनादरणोत्सुकः मेघगम्भीरनिनदो महारावणकुलान्तकः कालनेमि प्राणहारी मकरी सापमोक्षदः रसोरसज्ञः सम्मानो रूपं चक्षुः श्रुतिर्वचः घ्राणो गन्धस्पर्शनञ्च स्पर्शोऽहङ्कारमानगः नेति नेतीति गम्यश्च वैकुण्ठभजनप्रियः गिरीशो गिरिजाकान्तो दुर्वासा कविरङ्गिराः भृगुर्वसिष्ठच्यवनो नारदस्तुम्बरो मलः विश्वक्षेत्रो विश्वबीजो विश्वनेत्रश्च विश्वपः याजको यजमानश्च पावकः पितरस्तथा श्रद्धा बुद्धिक्षमा तन्द्रा मन्त्रो मन्त्रयितास्वरः राजेन्द्रो भूपतिरुण्डमाली संसारसारथिः नित्यसम्पूर्णकामश्च भक्तकामधुगुत्तमः गणपः केशवो भ्राता पिता माता च मारुतिः सहस्रमूर्धानेकास्य सहस्राक्षः सहस्रपात् कामजित् कामदहना कामः कामफलप्रदः मुद्रापहारी रक्षोग्नाच्छितिभारहरो बलः नगदश्रायुधो विष्णुर्भक्ता भयवरप्रदः दर्पः दर्पदो दंष्ट्रा शतमूर्तिरमूर्तिमान् महानिधिर्महाभागो महाभर्गो महर्धिदः महाकारो महायोगी महातेजा महाद्युतिः महासनो महानादो महामन्त्रो महामतिः महागमो महोदारो महादेवात्मको विभुः रौद्रकर्मा क्रूरकर्मा रत्ननाभः कृतागमः अम्बोधिलङ्घनः सिंहः सत्यधर्मप्रमोदनः जितामित्रो जयः सोमो विजयो वायुनन्दनः जीवदाता सहस्रांशुर्मुकुन्दो भूरि दक्षिणः सिद्धार्था सिद्धिदः सिद्धसङ्कल्पः सिद्धिहेतुकः सप्तपातालचरणः सप्तर्षिगणवन्दितः सप्ताब्धिलङ्घनो वीरः सप्तदीपोरुमण्डलः सप्ताङ्गराज्यसुगदः सप्तमातृनिसेवितः सप्तस्वरलोकमुकुटः सप्तहोतासुराश्रयः सप्तछन्दोनिधिः सप्तछन्दः सप्तजनाश्रयः सप्तसामोपगीतश्च सप्तपातालसंश्रयः मेधादः कीर्तिदः शोकाहारी दौर्भाग्यनाशनः सर्वरक्षाकरो गर्भदोषः पुत्रपौत्रदः प्रतिवादी मुखस्तम्भरुष्टचित्तप्रसादनः पराभिचारशमनो दुःखः बन्धमोक्षदः नवद्वारपुराधारो नवद्वारनिकेतनः नरनारायणस्तुत्यो नवनाथमहेश्वरः मेखलीकवची खड्गीभ्राजिष्णुर्जिष्णुसारथिः बाहुयोजनविस्तीर्णापुच्छः पुच्छः तासुरः दुष्टग्रहनिहन्ता चापि सा च ग्रहघातकः बालग्रहविनाशी च धर्मनेता कृपाकरः उग्रकृत्यश्चोग्रवेग उग्रनेतः शतक्रतुः शतमन्यूनुतः स्तुत्यः स्तुतिः स्तोता महाबलः समग्रगुणशाली च व्यग्रो रक्षो विनाशकः रक्षोऽग्निदाहो ब्रह्मेशः श्रीधरो भक्तवत्सलः मेघनादो मेघरूपो मेघवृष्टिनिवारकः मेघजीवनहेतुश्च मेघश्यामः परात्मकः समीरतनयो योद्धा नृत्यविद्याविशारदः
अमोघो मोघदृष्टिश्च इष्टदोरिष्टनाशनः अर्थो नर्थापहारी च समर्थो रामसेवकः अर्थिवंद्यो सुराराति पुंडरीकाक्षः आत्मभूः संकर्षणो विशुद्धात्मा विद्याराशिः सुरेश्वरः अचलोद्धारको नित्यः सेतुकृद् रामसारथिः आनन्दः परमानन्दो मत्स्यः कूर्मो निराश्रयः वाराहो नारसिंहश्च वामनोजमदग्निजः रामः कृष्णः शिवो बुद्धः कल्की रामाश्रयो हरिः नन्दी भृंगी च चण्डी च गणेशो गणसेवितः कर्माध्यक्षः सुराध्यक्षो विश्रामो जगतीपतिः जगन्नाथः कपीशश्च सर्वावासः सदाश्रयः सुग्रीवादिस्तुतो दान्तः सर्वकर्माप्लवङ्गमः नखदारितरक्षश्च नखयुद्धविशारदः कुशलः सुदनः शेषो वासिकस्तक्षकस्तथा स्वर्णवर्णो बलाढ्यश्च पुरुजेता घनासनः कैवल्यरूपः कैवल्यो गरुडः पन्नगोरगः किल्किलारावः तारातिर्गर्वपर्वतभेदनः वज्राङ्गो वज्रदष्ट्रश्च भक्तवज्रनिवारकः नखायुधो मणिग्रीवो ज्वालामाली च भास्करः प्रौढप्रतापस्तपनो भक्ततापनिवारकः शरणं जीवनं भुक्ता नानाचेष्टो ह्य चञ्चलः स्वस्तिमान् स्वस्तिदो दुःख सातनः पवनात्मजः पावनः पवनः कान्तो भक्तागः सहनो बली मेघनाधरिपुर्मेघनादसङ्गत राक्षसः क्षरोच्छरो विनीतात्मा वानरे सह सताङ्गतिः श्रीकण्ठ श्रीकण्ठश्च सहायः सह नायकः अस्थूलस्त्वनडुर्भर्गो दिव्यः संसृतिनाशनः अध्यात्म विद्यासारश्च हृदयात्मकुशलः सुधी अकल्मषः सत्यहेतुः सत्यदः सत्यगोचरः सत्यगर्भः सत्यरूपः सत्यः सत्यपराक्रमः अञ्जनाप्राणलिङ्गश्च वायुवंशोद्भवः शुभः भद्ररूपो रुद्ररूपः स्वरूपश्चित्ररूपधृक् मैनाकबन्दितः सूक्ष्मदर्शनो विजयो जयः क्रान्तदिङ्मण्डलो रुद्रः प्रकटीकृतविक्रमः कम्बुकण्ठः प्रसन्नात्मा ह्रस्वनाशो वृकोदरः लम्बौष्ठः कुण्डली चित्रमाली योगविदाम्बरः विपश्चित्कविरानन्द विग्रहो नल्पशासनः फाल्गुनी सूनुरव्यग्रो योगात्मा योगतत्परः योगविद्योगकर्ता च योगयो निर्दिगम्बरः आकारादिहकारान्ता वर्णनिर्मितविग्रहः उलूखलमुखः सिद्ध संस्तुतः प्रथमेश्वरः श्लिष्टजङ्घः श्लिष्टजानुः श्लिष्टपाणिः शिखाधरः सुशर्मामितशर्मा च नारायणपरायणः जिष्णुर्भविष्णुरोचिष्णुर्ग्रसिष्णुः स्थाणुरेव च हरिरुद्रानुशेकोऽथ कम्पनो भूमिकम्पनः गुणप्रवाहः सूत्रात्मा वीतरागस्तुतिप्रियः नागकन्याभयध्वंसी रुक्मवर्णः कपालभृत् अनाकुलो भवोपायो नपायो वेदपारगः अक्षरः पुरुषो लोकानाथऋक्षप्रभुर्दृढः अष्टाङ्गयोगफलभुक् सत्यसन्धः पुरुष्टुतः अश्मशानस्थाननिलयः प्रेतविद्रावणक्षमः पञ्चाक्षरपरः पञ्चमात्रिको रञ्जनध्वजः योगिनी वृन्दवन्द्यश्रीः शत्रुघ्नोऽनन्तविक्रमः ब्रह्मचारीरिन्द्रियरिपुर्धृतदण्डो दशात्मकः अप्रपञ्चः सदाचारः शूरसेनाविदारकः वृद्धः प्रमोदः आनन्दः सप्तदीपपतिन्धरः नवद्वारपुराधारः प्रत्यग्रः सामगायकः षट्चक्रधाम स्वर्लोकाभयकृन्मानदोमदः सर्ववश्यकरः शक्तिरनन्तोऽनन्तमङ्गलः अष्टमूर्तिनयोपेतो विरूपः सुरसुन्दरः धूमकेतुर्महाकेतुः सत्यकेतुर्महारथः नन्दिप्रियः स्वतन्त्रश्च मेखिलीडमुरुप्रियः लौहाङ्गः सर्वविद्धन्विखण्डलः सर्व ईश्वरः फलभुक्फलहस्तश्च सर्वकर्मफलप्रदः धर्माध्यक्षो धर्मपालो धर्मो धर्मप्रदोऽर्थदः पञ्चविंशतितत्त्वज्ञस्तारको ब्रह्मतत्परः त्रिमार्गवसतिर्भीमः सर्वदुःखनिबर्हणः ऊर्जस्वान्निष्कलः सूलिमौलिर्गर्जनिसाचरः रक्ताम्बरधरो रक्तो रक्तमाल्यो विभूषणः वनमाली शुभाङ्गश्च श्वेतः श्वेताम्बरो युवा जयो जय परिवारः सहस्रवदनः कपिः शाकिनी डाकिनी यक्ष रक्षोभूतप्रभञ्जकः सद्यो जातः कामगतिर्ज्ञानमूर्तिर्यशस्करः शम्भुतेजाः सार्वभौमो विष्णुभक्तः प्लवङ्गमः।
चतुर्नवतिमन्त्रज्ञः पौलस्त्यबलदर्पः सर्वलक्ष्मीप्रदः श्रीमान् अङ्गदप्रिय ईडितः स्मृतिबीजं सुरेशान संसारभयनाशनः उत्तमः श्रीपरिवारः श्रितो रुद्रश्च कामधुक् उत्तमः श्रीपरिवारः श्रितो रुद्रश्च कामधुक् मंत्रमहार्णवे पूर्वखंडे नवमतरंगे श्रीरामकृतं श्रीहनुमत्सहस्रनामस्तोत्रं जय जय श्री हनुमदार्पणमस्तु। प्रिय मित्रों, मंगलवार के दिन जो भी व्यक्ति भगवान हनुमान जी के इन 1000 नामों को श्रवण करता है उसके संपूर्ण कार्य सिद्ध हो जाते हैं, यह प्रत्यक्ष अनुभूत है। यदि अभी तक आपने हमारे चैनल को सब्सक्राइब नहीं किया तो सब्सक्राइब करें, वीडियो को शेयर करें, लाइक करें, और यदि अभी तक आपने बेल आइकन के बटन को नहीं दबाया उसे दबा लें ताकि अगले वीडियो की सूचना आपको मिल सके। मिलते हैं एक और अच्छे वीडियो के साथ। जय श्री राम।